सम्मान्याः सुधीयः विगते दिवसे अस्माभिः वैयाकरण सिद्धांत कौमुद्याः उत्तरार्धभागस्य व्याख्या प्रकृता। तत्र प्रथमे दिवसे उत्तरार्धभागस्य मंगलाचरण श्लोकस्य व्याख्या प्रारब्धा। सा अपरिसमाप्ता वर्तते। तस्य शेषभागस्य व्याख्या इदानीं कर्तुं प्रारभ्यते। मंगलाचरण श्लोकोऽस्ति श्रौत्रार्हन्ति चणैर्गुण्यैर् महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। अत्र पदच्छेदपूर्वकं सरलस्य अन्वयस्य निर्देशपुरस्सरं प्रतिपदं सविग्रहं व्याख्यानं प्रदर्शितं। यथा श्रौत्रार्हन्ति चणैः इति पदस्य गुण्यैः इति पदस्य महर्षिभिः इत्येतस्यापि पदस्य अहर्दिवम् इत्यस्य व्ययस्य तोष्टूयमानः इति यङन्त स्तु धातोः कर्मणि लटि शानजन्तस्य अपि इति अव्ययस्य आपाततः प्रतीयमान विरोधद्योतकस्य अगुणः इति पदस्य च व्याख्या यथा तथा कृता। इदानीम् अवशिष्टयोः विभुः विजयते तराम् इत्यनयोः पदयोः व्याख्याम् आचरितुम् इदानीं प्रयत्यते। विभुः अर्थात् व्यापकः यः परमात्मा। विभु शब्दस्य निष्पत्तिः विपूर्वकात् भू धातोर् डू प्रत्यये कृते सति भवति। विप्रसंभ्यो द्वसंज्ञायाम् इति सूत्रं वर्तते। अनेन सूत्रेण वि इत्युपसर्गपूर्वकात् प्र इत्युपसर्गपूर्वकात् सम इत्युपसर्गपूर्वकात् च भू धातोः कर्तरि डू प्रत्ययो भवति। भी इति उपसर्गपूर्वकः अत्र भू धातुः वर्तते। अस्मात् धातोः डू प्रत्यये कृते तत्र डकारस्य अनुबन्धस्य लोपे उ इत्यवशिष्यते। प्रत्ययस्य डित्तु सामर्थ्यात् भत्वा भावेपि भू इति धातोः टेः उकारस्य लोपो भवति। ततः धातौ भकारमात्रम् अवशिष्यते, प्रत्यये च उकारः अवशिष्यते। तयोर्योगे भू इति रूपं जायते। वि इत्युपसर्गः, उपसर्गयोगे विभु शब्दः संपद्यते। अस्मात् पुल्लिङ्गे प्रथमैकवचने सौ विभुः इति रूपं निष्पद्यते। विपूर्वकस्य भू धातोः व्याप्तिः अर्थः। अतः
विभु शब्दस्य अर्थः अस्ति व्यापकः। कः? परमात्मा। अग्रे क्रियावाचकं पदं वर्तते बीजायते तराम् इति। अस्य पदस्य सिद्धिः ज्ञातव्या। अत्र वि इत्युपसर्गपूर्वकः जी जये इति धातुः वर्तते। यद्यपि जी धातुः परस्मैपदी अस्ति, लटि लकारे तस्य रूपं भवति प्रथम पुरुषैकवचने जयति इति। सत्यमेव जयति नानृतम्। उपनिषदि जयति एतादृशः एव प्रयोगः वर्तते। अस्माकं राष्ट्रीये वाक्ये सत्यमेव जयते इत्यत्र आत्मने पदं कस्मात् ग्रन्थात् कस्याः उपनिषदः गृहीतः इति अन्वेष्टव्यं विद्वद्भिः। भवतु नाम परस्मैपदी जी धातुः वर्तते, किन्तु वि इत्युपसर्गयोगे सः आत्मने पदं लभते। विपराभ्यां जेः इति सूत्रेण विपूर्वकः परापूर्वकश्च जी धातुः आत्मने पदे प्रयुक्तो भवति। अतः विजयते पराजयते एतादृशः प्रयोगः सिद्धो भवति। अत्र वि इत्युपसर्गपूर्वकः अस्ति, अतः आत्मने पदं संजातं, तस्मात् विजयते इति रूपम् अस्ति। अग्रे तरप प्रत्ययः अस्ति। विजयते तर। अयं तरप प्रत्ययः तद्धितः अस्ति। अतिशायने अर्थे अतिशायने तमविष्ठनौ इति सूत्रेण तमप इष्ठन् इत्येतौ प्रत्ययौ भवतः सुबन्तात्। ततः तिङश्च इति सूत्रं वर्तते। तेन सूत्रेण तिङन्तात् अपि प्रत्ययो विहितः। यद्यपि ज्ञाप्रातिपदिकात् इत्यधिकार सूत्रं वर्तते, अतः प्रातिपदिकात् एव तत्प्रकृतिक सुबन्तात् सुबन्तात् तद्धितोत्पत्तिः इति सिद्धान्तात् प्रातिपदिक प्रकृतिक यत् सुबन्तं प्रातिपदिक प्रकृतिकं यत् सुबन्तं तस्मात् सुबन्तात् तद्धिताः उत्पद्यन्ते इति सिद्धान्तः अस्ति। सुबन्तात् तद्धितोत्पत्तिर्भवति, तिङन्तात् तु तद्धितस्य उत्पत्तिः अप्राप्तः। अतः तिङश्च इति सूत्रेण तिङन्तात् अपि तमप्रत्ययस्य उत्पत्तिर्विहिता। तदनन्तरं सूत्रं वर्तते यत् अत्र प्रवर्तिष्यते द्विवचन विभज्योपपदे तरबीयसुनौ। द्विवचने अर्थात द्वित्वार्थ विशिष्ट प्रतिपादके किंबा द्वित्व विशिष्टार्थ प्रतिपादके उपपदे विभज्ये अर्थात विभक्तव्ये च उपपदे सति प्रयुक्ते सति वाक्ये तरप इयसुनौ एतौ अपवादभूतौ स्तः तमविष्ठनौ। तमविष्ठनौ उत्सर्गौ प्रत्ययौ स्तः, तयोः अपवादभूतौ प्रत्ययौ विहितौ तरप इयसुनौ। तरप च इयसुं च एतौ प्रत्ययौ भवतः। अस्मिन् सूत्रे अतिशायने तमविष्ठनौ इति सूत्रात्
अतिशायने इति पदस्य अनुवृत्तिः अस्ति, किंच तिङश्च इति सूत्रस्यापि अनुवृत्तिरस्ति। अतः यथा तिङश्च इति सूत्रेण तमभवति तथैव द्विवचन विभज्योपपदे तरबीयसुनौ इति सूत्रेण अपि तिङन्तात् अपि तरप्रत्ययो भवति। स तरप्रत्ययः अत्र अतिशये अर्थे विहितः। अतिशयेन विजयते इति विजयते तराम्। विजयते इत्यग्रे तरप प्रत्ययो योजनीयः। तरप प्रत्ययोगे विजयते तर इति रूपं जातम्। अस्मात् तरबन्तात् तरपः घ संज्ञा अस्ति, तरप तमपौघः इति सूत्रेण घान्तात् तरबन्तात् स्वार्थे आमुः प्रत्ययो विधीयते। केन सूत्रेण? किमेत् तिङ व्ययघा दाम्यो द्रव्य प्रकर्षे। किम एत तिङ अव्यय एभ्यः परः यः घः। किम एत एत एकारः अब तिङ अव्ययम् एभ्यः परः यः घ संज्ञकः प्रत्ययः तर प्रत्ययः तम प्रत्ययो वा तदन्तात् घान्तात् स्वार्थे आमुः प्रत्ययो भवति। विजयते तर इति अत्र तिङन्तात् विहितः घः तर प्रत्ययः अस्ति। अतः तस्मात् तरबन्तात् आमुः प्रत्ययो विधीयते। तर्हि किं जायते रूपं? विजयते तर आम। आमौ उकारः अनुबन्धः, तस्य लोपो भवति, आम अवशिष्यते। विजयते तर आम इति रूपं जातं। तरपः अकारस्य यस्यति च इति लोपे वर्ण सम्मेलने विजयते तराम इति रूपं निष्पन्नम्। अस्य अव्यय संज्ञा विधीयते। केन सूत्रेण? तद्धितश्चा सर्वविभक्तिः इति सूत्रेण। सर्वविभक्तिकः यः तद्धितः तस्य अव्यय संज्ञा तद्धितान्तस्य अव्यय संज्ञा भवति। अत्र भाष्यकृता परिगणितेषु तद्धितेषु तशिलादिषु आमः अपि परिगणनं कृतमस्ति। अतः आम इति असर्वविभक्तिकः तद्धितः तस्मात् आमन्तस्य भवति अव्यय संज्ञा। अव्ययत्वात् उत्पन्नस्य सुपः लुग् भवति। एवं च विजयते तराम इति रूपं निष्पद्यते। अस्य पदस्य अर्थो भवति अतिशयेन विजयते। विजयते अर्थात सर्वोत्कर्षेण वर्तते। उत्कर्षेण वर्तनं जयः। परमात्मा सर्वोत्कर्षेण वर्तते। जगति परमात्मनः अधिकः कोऽपि नास्ति। किं नाम अधिकः? तेन समोऽपि कोऽपि नास्ति। यतो हि स एव परमात्मा एक एव सद्वस्तु वर्तते। सत् परमात्मा एव, ब्रह्मैव सत्। अन्यत् सर्वं मिथ्यापदवाच्यम्। असत् इति न मिथ्यापदवाच्यम्। मिथ्या असत् न भवति। अन्तरम् अस्ति, भेदो अस्ति।
ब्रह्म सत्यम जगन मिथ्या जीवो ब्रह्मैव न परः। श्लोकार्धेन प्रवक्ष्यामि यदुक्तं ग्रंथकोटिभिः ब्रह्म सत्यम जगन मिथ्या जीवो ब्रह्मैव न परः इति आद्य जगद गुरुणा भगवता श्रीमच्छंकराचार्येण निगदितम् अस्ति। सत्यं वस्तु ब्रह्म ब्रह्मैव वर्तते। सदैव सौम्येदमग्रमासीदेकमेवाद्वितीयम् एकम् अद्वितीयं सत् एव अग्रे सृष्टेः आदौ सृष्टेः प्राक् आसीत् तदेव मध्येपि अस्ति तदेव अन्तेपि सृष्टेर्विनाशेपि लयेपि भविष्यति स एव भविष्यति अथवा तदेव भविष्यति। ब्रह्मपद वाच्यम सत् सत्पद वाच्यम ब्रह्म ब्रह्म सत् अस्ति परमात्मा सन् अस्ति स एव सन् अस्ति अतः सः सर्वोत्कर्षेण वर्तते अतिशयेन विजयते। अयं सामान्यतया कश्चन अर्थः उदीरितः। अत्र तरप्रत्यय विषये कापि जिज्ञासा विधातव्या श्रोतुम् इष्यते यदि भवद्भिः श्रोतुम् इष्यते तर्हि वक्तव्यम्। यथा पूर्वम् उक्तं तरप्रत्ययः तिङन्तात् अपि भवति सुबन्तात् तु भवत्येव। अत्र तरप्रत्ययः कस्मात् शब्दात् विधीयते विजयते इत्यस्मात् शब्दात् अग्रे तरप्रत्ययः अस्ति तर्हि किं विजयते इत्यस्मात् शब्दात् तरप्रत्ययो विधीयते। यदि उच्यते आम तर्हि नास्ति संभवः सः। कुतः विजयते इति शब्दः सुबन्तम् अपि नास्ति तिङन्तम् अपि नास्ति। यतोहि अत्र पदद्वयं वर्तते वि इति सुबन्तं पृथक् पदम् जयते इति तिङन्तं पृथक् पदम्। अनयोः पदयोः समुदायः विजयते। विजयते इत्यस्मात् तु भवितुं नार्हति यतोहि विजयते इति पद समुदायः सुबन्तोऽपि नास्ति तिङन्तोऽपि नास्ति। तिङन्तः केवलं जयते अस्ति। तर्हि कथं विजयते इत्यस्मात् तरप्रत्ययो भवति इति आशंका कर्तुं शक्यते। तस्य उत्तरे वक्तव्यं यत् तरप्रत्ययः जयते इत्यस्मात् तिङन्तात् एव भवति न तु विजयते इति समुदायात्। विजयते इति समुदायात् तु भवितुं नैवार्हति। तर्हि जयते इति तिङन्तं यत् पदं तस्मात् तरप्रत्ययो भवति। जयते इति तिङन्तात् तरप्रत्यय विधाने नास्ति काचित् अनुपपत्तिः तु भवितुम् अर्हति। किन्तु तत्रापि शंका जायते यत् जयते इत्यत्र आत्मनेपदं विशब्द सापेक्षम् अस्ति। वि इत्युपसर्ग योगे एव आत्मनेपदं जातम्। यदि वि इत्युपसर्ग योगो न स्यात् तर्हि तु अत्र आत्मनेपदम् अपि न स्यात्। तर्हि तु जयति तराम इति रूपं भवेत्।
वी शब्द सापेक्षता वर्तते आत्मनेपद विधाने। अतः जयते इति यत् तिङन्तं तत्तु वी शब्द सापेक्षम। वी शब्द सापेक्षतया तस्मात् तरप इति तद्धित योगो भवितुं नार्हति। असामर्थ्यात् समर्थः पद विधि इत्यस्य अधिकारात् पद संबंधी यो विधि स समर्थाश्रितो बोध्यः। सामर्थ्याभावात् जयते इत्यस्मात् तिङन्तात् अपि तरप प्रत्ययोत्पत्तिर्भवितुं नार्हति। तर्हि कथं तरप प्रत्ययः अत्र संजातः इति शंका पुनरपि तथैव आसन्ना वर्तते। अस्य समाधानं गुरुभिः विद्वद्भिः आचार्यैः निगदितं यत् आम सत्यमस्ति यद् भी शब्द सापेक्षतयैव विजयते इत्यत्र आत्मनेपदं विहितम् अस्ति, परन्तु विः उपसर्गः अस्ति। उपसर्गाः द्योतकाः भवन्ति न तु वाचकाः। उपसर्गाणां द्योतकत्वम् अस्ति। धातुः एव तासां तासां सर्वासां क्रियाणां वाचको भवति। उपसर्गस्तु तेषां तेषां अर्थस्य द्योतकः एव भवति। अतः वि इत्युपसर्गस्य पृथक् अर्थो नास्ति। अतः अर्थाभावात् तत् शाकांक्षत्वं जयते इत्यत्र वक्तुं न शक्यते। तस्मात् सामर्थ्यसत्वात् तद्धितोत्पत्तौ न काचित् अनुपपत्तिः अत्र द्रष्टव्या वक्तव्या। अतः जयते इत्यस्मात् तिङन्तात् तरप प्रत्ययोत्पत्तौ तरबन्तात् आमु प्रत्यये विजयते तराम् इति शब्द सिद्धिः सम्यक्तया संपन्ना। यस्य पदस्य अर्थः विभुः व्यापकः परमात्मा सर्वोत्कर्षेण वर्तते। अद्वैत वेदांत सिद्धान्तः अत्र प्रतिपादितः श्रीमद्भिः भट्टोजी दीक्षितैः मंगलाचरण श्लोक व्याजेन। व्याकरण शास्त्रमपि अद्वैत सिद्धांत प्रतिपादकम् एव वर्तते। अतएव उक्तम् अनादिनिधनं ब्रह्म शब्द तत्वं यदक्षरम् विवर्ततेऽर्थ भावेन प्रक्रिया जगतो यतः। जगतः प्रक्रिया यस्मात् शब्द ब्रह्मणः विवर्त रूपेण प्रकाशितो भवति। परमात्मनः विवर्तः अस्ति अयं संसारः, न तु परिणामः। परिणाम विवर्तयोः भेदः। सतत्वतो अन्यथा प्रथा विकार इत्युदीरितः। विकारः परिणामः। अतत्वतो अन्यथा प्रथा विवर्त इत्युदीरितः। यः अतात्विकः अन्यथा भावः स भवति विवर्तः। यः तात्विकः अन्यथा भावः स भवति परिणामः अथवा विकारः। दुग्धस्य परिणामः दधि, स तात्विकः अन्यथा भावः अस्ति। कृतेपि कोटिशः प्रयासे दधि पुनः दुग्ध रूपेण द्रष्टुं कथमपि न शक्यते। एकदा दधि निष्पन्नं संजातं निर्मितं तर्हि तस्य पुनः दुग्धकरणं कथमपि न सम्भवम्। अयं
विकारः अस्ति, परिणामः अस्ति। परन्तु तमसि अंधकारे रात्रौ मार्गे वक्रभावेन पतितः यह रज्जुः, सा रज्जुः दूरतः आगच्छता पुरुषेण सर्पः इति भावेन दृश्यते। स च द्रष्टा पुरुषः सर्पं पश्यन् भीतोऽपि भवति, पलायते अपि, पुनः दण्डम् आनयति, प्रकाशं दीपम् आनयति। दीपस्य प्रकाशे यदा पश्यति तदा तत्र सर्पो न भवति, किन्तु तत्र रज्जुः अवतिष्ठते। रज्ज्वाः यः सर्परूपः अन्यथा भावः स अतात्विकः अस्ति। अज्ञानवशात्, अंधकार रूपा ज्ञानवशात् वस्तुतः रज्जुस्वरूपेण विद्यमानं वस्तु सर्परूपेण भासते। तथैव मायावशात् एकं यत् सद्वस्तु ब्रह्म तदेव समस्त जगत प्रपंच रूपेण भासते, दृश्यमानो भवति। अज्ञानेन यदा अज्ञानं विनष्टं भवति तदा प्रपंचो न तिष्ठति, अपितु सद्वस्तु ब्रह्मैव तिष्ठति। ज्ञायते किमपि किमपि, स एव सिद्धान्तः अत्र प्रकटितः। विभुः विजयतेतराम् इत्युक्त्वा तस्यैव संकेतः कृतः। तोष्टूयमानोऽपि अगुणः, वस्तुतः परमात्मा अगुणः निर्गुणः वर्तते, किन्तु व्यावहारिक सत्यतायां तस्य जगत्कर्तृत्वादिकम् अनन्ताः गुणाः सन्ति। ये गुणाः अहर्निशम् अहरहः मुनिभिः ऋषिभिः वेदविद्भिः विद्वद्भिः गीयन्ते कीर्त्यन्ते प्रकाश्यन्ते च। मन्ये इदानीम् अस्य श्लोकस्य अर्थः अवगतः भवेत् भवद्भिः। इदानीम् अग्रे द्वितीयः श्लोकः वक्तव्यः। तत्र व्याख्या अधिका नास्ति, अतः तस्यापि व्याख्यानम् अत्रैव भवतु। द्वितीयः श्लोकः वर्तते पूर्वार्धे कथितास्तुर्य पंचमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्याय गोचराः। अस्य ग्रन्थस्य वैयाकरण सिद्धांत कौमुदी इत्याख्यस्य भागद्वयम्। एकः पूर्वार्धो भागः मुनित्रयम् इति मंगलाचरणम् आरभ्य संज्ञा प्रकरणम् आरभ्य तद्धितानन्तरं निरुक्त प्रक्रियां यावत् यानि यानि प्रकरणानि सन्ति तेषां सर्वेषां समवायः पूर्वार्धभागः। पूर्वार्धभागे संज्ञा प्रकरणात् आरब्धम्, अन्ते दुरुक्त प्रक्रिया वर्तते। दुरुक्त प्रक्रियातः पूर्वं तद्धिताः प्रत्ययाः बहुषु प्रकरणेषु व्याख्याताः। ततः पूर्वं समासाः, ततः पूर्वं कारकं, ततः पूर्वं स्त्री प्रत्ययाः, ततः पूर्वं षड्लिङ्गेषु शुप् प्रत्ययाः, ततः पूर्वं सन्धयः। प्रारंभे तो संज्ञा प्रकरणम् अस्ति। तत्र पूर्वार्धे ये प्रत्ययाः निरूपिताः सन्ति बाहुल्येन। के प्रत्ययाः सन्ति? सुप्रत्ययाः षड्लिङ्गेषु
स्त्री प्रत्यय प्रकरणे स्त्री प्रत्ययाः टाङ्निवादयः तद्धितेषु तद्धित प्रत्ययाः समासान्त सहिताः एते प्रत्ययाः बाहुल्येन पूर्वार्धे निरूपिताः। एते प्रत्ययाः पाणिनीयायाः अष्टाध्यायीयाः तुर्ये अर्थात चतुर्थे पंचमे च अध्याये सन्ति। अतः उक्तं पूर्वार्धे कथिताः के कथिताः तुर्य पंचमाध्यायवर्तिनः प्रत्ययाः। अष्टाध्याय्याः तुर्ये अर्थात चतुर्थे पंचमे च अध्याये ये वर्तन्ते ते प्रत्ययाः अस्य ग्रन्थस्य वैयाकरण सिद्धांत कौमुदी इत्याख्यस्य पूर्वार्ध भागे अस्माभिः सप्रपंचम निरूपिताः। तत्र प्रासंगिकतया तृतीयाध्यायस्यापि प्रत्ययाः विप्कुन्नाद् विप्कुन् इत्यादयः आगताः सन्ति षड्लिंग प्रकरणेषु ऋत्विक ददृक् स्रग् दृगुष्णे इत्यादि सूत्रेण स्पृशोनुदके क्विन् इत्यादि सूत्रेण ते तु प्रासंगिकतया आगताः सन्ति। मुख्यतः बाहुल्येन चतुर्थाध्यायगतानां पंचमाध्यायगतानां च प्रत्ययानां निरूपणं तत्र पूर्वार्धे वर्तते। तुर्यश्च पंचमश्च तुर्य पंचमौ च तौ अध्यायौ तुर्य पंचमाध्यायौ तत्र वर्तन्ते तुर्य पंचमाध्यायवर्तिनः ते च ते प्रत्ययाः पूर्वार्धे कथिताः अस्माभिः निरूपिताः। तुर्य शब्दस्य सिद्धिं जानन्ति। तुर्य शब्दस्य अर्थः चतुर्थः। कथं? चतुर्णां पूरणः तुर्यः। तुर्यः इत्यपि भवति तुरीयः इत्यपि भवति चतुर्थः इत्यपि भवति। चतुर्थ पर्यायाः इमे शब्दाः सन्ति। त्रयः शब्दाः तुर्यः तुरीयः चतुर्थः। संख्यावाचक चतुर शब्दात् रेफान्त चतुर शब्दः संख्यावाचकः। अकारांत चतुर शब्दस्तु निपुणवाचकः। चतुरः निपुणः कुशलः। रेफान्त चतुर शब्दः संख्यावाची यस्य पुल्लिंगे चत्वारः स्त्रीलिंगे चतस्रः नपुंसकलिंगे चत्वारि इति प्रथमायां बहुवचने प्रयोगो भवति। तस्मात् चतुर शब्दात् चतुर्णां पूरणः इत्यस्मिन् अर्थे पूरणे अर्थे भवति डट् प्रत्ययः। तस्य पूरणे डट् इति सूत्रेण सप्रत्ययः चतुर्थ शब्दे अस्ति, पंचम शब्दे अस्ति, षष्ठ शब्दे अस्ति, सप्तम शब्दे अस्ति। तस्य अपवादोस्ति चतुरश्चयतावाद्यक्षरलोपश्च इति वार्तिकेन अपवाद प्रत्ययः अस्ति छ प्रत्ययः यत् प्रत्ययश्च चतुर शब्दात् चतुरश्चयतौ चतुर शब्दात् पूर्णे अर्थे छ प्रत्ययोपि भवति यत् प्रत्ययोपि भवति। आद्यक्षर लोपश्च चतुर इति प्रातिपदिकस्य यत् आदि अक्षरं च चकाराकार समुदाय च तस्य लोपोपि भवति छ प्रत्यय परे यत् प्रत्यय परे। चतुर्णां पूर्णः इत्यस्मिन् अर्थे चतुर शब्दात् चतुरश्चयतावाद्यक्षर लोपश्च इति वार्तिकेन छ प्रत्यये छस्य ई आदेशे चतुर ईय चतुर इत्यस्य च शब्दस्य लोपे तुर
ईय वर्ण सम्मेलने तुरीय इति प्रातिपदिकं जायते। तथैव यत् प्रत्यये चतुर्य च शब्द लोपे तुर्य सम्मेलने तुर्य इति रूपं जायते। एवं च तुर्य शब्दस्य सिद्धिः। पक्षे डटि प्रत्यये डटि प्रत्यये परे थुगागमे षट् कति कतिपय चतुराम थुक् इति सूत्रेण थुगागमे भवति चतुर्थ शब्दस्य सिद्धिः। त्रयः शब्दाः सन्ति। एवमेव पंचानां पूर्णः पंचमः। पंचन शब्दात् पूर्णे अर्थे डट् प्रत्ययो भवति। अत्र मडागमो भवति। मट् नान्तादसंख्यादेर् मट् इति सूत्रेण मटि कृते मटि मकारः अवशिष्यते। पंचन म पंचन इत्यस्य नकार लोपे न लोप प्रातिपदिकान्तस्य पंचम इति रूपं जायते। एवं चतुर्य शब्दस्यापि सिद्धिः जाता, पंचम शब्दस्यापि सिद्धिः जाता। तुर्यश्च पंचमश्च तुर्य पंचमौ तुर्य पंचमौ चतौ अध्यायौ तुर्य पंचमाध्यायौ तत्र वर्तन्ते इति तुर्य पंचमाध्याय वर्तिनः प्रत्ययाः। प्रत्ययाः इति विशेष्यपदं वर्तते। ते प्रत्ययाः ग्रन्थस्य पूर्वार्धे कथिताः, उत्तरार्धे तु तृतीयाध्याय गोचरा प्रत्यया अथ कथ्यन्ते तृतीयाध्याय गोचरा। अथ इदानीम् उत्तरार्ध भागे तृतीयाध्याये अष्टाध्याय्याः तृतीये अध्याये ये प्रत्ययाः कथिताः सन्ति तत्र भगवता पाणिनिना तेषां प्रत्ययानाम् अत्र निरूपणं भविष्यति। ते प्रत्ययाः सन्ति तिङ् प्रत्ययाः लडादेश रूपाः। दशलकाराः तेषाम् आदेशाः तिङ् प्रत्ययाः किञ्च कृत् प्रत्ययाः। कृदतिङ् इति सूत्रेण येषां संज्ञा विहिता ते कृत् संज्ञकाः प्रत्ययाः। एतेषां प्रत्ययानाम् अन्येषामपि निजादीनां वर्णनम् अत्र उत्तरार्धे भागे भविष्यति। भवतु नाम अत्रैव विरामो विधातव्यः। एकं निवेदनं वर्तते यत् ये विद्वांसः सुधियः भवन्तः श्रोतारः सन्ति, भवन्तो यदि शृण्वन्ति एतद् व्याख्यानं तर्हि अत्र व्याख्याने भवद्भिः याः काश्चित् त्रुटयः दृश्यन्ते तासां त्रुटीनां सूचना अस्मान् प्रति यदि दास्यते तर्हि भवताम् अहं कृतज्ञो भविष्यामि। किञ्च परिष्कारार्थं यान् परामर्शान् भवन्तः प्रेषयिष्यन्ति तान् अपि अहं कृतज्ञतापूर्वकं स्वीकरिष्यामि इत्येव निवेदनं कृत्वा अद्य अत्रैव विरम्यते। ओम शान्ति शान्ति शान्ति।